आरंभं करोमि। श्रीशंकराचार्य नवावतारं विश्वेश्वरं विश्वगुरुं प्रणम्य वेदान्तशास्त्र श्रवणालसानां बोधाय कुर्वे कमपि प्रबन्धम्। सप्ताहत्रयादारभ्य अस्माभिः सिद्धान्तबिन्दुग्रन्थः पठ्यमानः अस्ति। किं किं जातम् इति एकदा स्मारयामि। अयं ग्रन्थः कुतः आरभ्यते इति आदौ विचारः कृतः। दशश्लोकी ग्रन्थस्य प्रणयनं कुतः कर्तव्यम् इति विषयेपि विचारः कृतः। ततः अनन्तरं तत् त्वं पदार्थयोः विषये निरूपणम् आरब्धम्। तत्र त्वं पदार्थः अभ्यर्हितः इति कृत्वा तस्यैव प्रथमं शास्त्रेण निरूपणीयत्वं वर्तते, अतः तदेव निरूप्यते इति च आरब्धम्। ततः अनन्तरं प्रथमश्लोकस्य अर्थः निरूपितः। पश्चात् अध्यासः भवितुं नार्हति। अध्यासः आत्मनि अनात्मनः वा विपरीतरूपेण वा अध्यासः भवितुं नार्हति इति उक्तम्। ततः अनन्तरम् अध्यासस्य उपपादनं च कृतम्। आत्मनि अनात्मनः आरोपः भवति, अनात्मनि आत्मनि च अनात्मनः आरोपः भवति इति निरूपणं कृतम्। तत्र म्यूट् कुर्वन्ति वा? अन्येषां कृते अन्यैः यथा सम्भाषणं कर्तुं नैव शक्येत तद्वत्। आरोपः स्वरूपेण, अनात्मनि आत्मनः आरोपः संसर्गतया इति च निरूपणं कृतम्। ततः अनन्तरम् अध्यासस्य कारणं किम् इति विचारः आरब्धः। अध्यासस्य कारणम् अविद्या इति च उपस्थापनं कृतं। सा च अविद्या धर्मिग्राहकप्रमाणेन आत्मनि अध्यस्ततया सिद्ध्यति इति च उपपादनं कृतम्। पश्चात् यदि अविद्याध्यासः अनादिः तर्हि स्मृतिरूपः परत्रपूर्वदृष्टावभासः अध्यासः इति भाष्यपङ्क्तेः समन्वयः कथम् इति प्रश्नः। ततः अनन्तरं कार्याध्यासाभिप्रायं तद्वाक्यम् इति च समाधानं जातम्। ततः अनन्तरम् अध्यासनिरूपणस्य प्रयोजनं प्रतिपादितं। बिम्ब प्रतिबिम्बवादादिनिरूपणम् अध्यासनिरूपणस्य प्रयोजनम् इति। तत्र अनेक आचार्याणाम् अनेकानि मतानि उपस्थापितानि। ततः अनन्तरं वस्तुनि विकल्पाः न सम्भवन्ति। एवं स्थिते प्रकृते किं मतम् उपादेयं किं न उपादेयम् इति प्रश्नः कृतः। ततः अनन्तरं समाधानं कृतम्। अद्वितीयम् आत्मतत्त्वम् एव फलवत्, तदेव शास्त्रस्य प्रमेयं वर्तते। तद् उपपादनार्थम् एव बिम्बेश्वरादिव्यवस्थाः कल्पिताः। याः व्यवस्थाः कल्पिताः ताः श्रुत्या अनूदिताः सन्ति। वस्तुतः वक्तव्यम् इति चेत् पुरुषेण तावत् लोके ईश्वरः जीवः इत्यादिः अनुभूयते। तदादाय एव श्रुत्या अनुवादमात्रं क्रियते इति च उक्तम्। फलवत्सन्निधौ अपलं तदङ्गम् इति न्यायः च अत्र उपपादितः। तस्मिन् दिने पाठनवेलायां मया ज्योतिष्टोमयागस्य अङ्गभूताः प्रयाजादयः इति कथनं कृतमासीत्। तथा मास्तु, दर्शपूर्णमासस्य अङ्गभूताः प्रयाजादयः इति भवतु, तदेव समीचीनं। तस्मिन् पाठे यत् पाठितं तत् त्यजन्तु इति। एतावत् जातमासीत्। अन्ते यत् जातं तत् पुनः एकदा पठ्यते। पश्यन्तु। ननु वस्तुनि विकल्पा संभवात् कथं परस्परविरुद्धमतप्रामाण्यम्। तस्मात् किमत्र हेयं किमुपादेयम् इति चेत् न कः एवमाह वस्तुनि विकल्पो न संभवति इति। स्थाणुर्वा पुरुषो वा राक्षसो वा इत्यादि विकल्पस्य वस्तुनि अपि दर्शनात् अतात्विकी सा कल्पना
पुरुषबुद्धिप्रभवा इयं तु शास्त्रीया जीवेश्वरविभागादिव्यवस्था इति चेत् नूनम् अतिमेधावी भवान्। अद्वितीय आत्मतत्त्वं हि प्रधानं फलवत्वात् अज्ञातत्वाच्च प्रमेयं शास्त्रस्य। जीवेश्वरविभागादिकल्पनास्तु पुरुषबुद्धिप्रभवा अपि शास्त्रेण अनूद्यन्ते तत्त्वज्ञानोपयोगित्वात्। फलवत्सन्निधौ अफलं तदङ्गम् इति न्यायात् भ्रमसिद्धस्य अपि श्रुत्या अनुवादसम्भवात्। श्रुतिः भ्रमसिद्धम् अर्थम् अनुवदति, यथा स्वप्ने सिद्धाः अर्थाः भ्रमसिद्धाः अर्थाः तेषाम् अर्थानाम् अनुवादं करोति, तद्वत् अनुवादः भवितुम् अर्हति इति जातम्। इतः परं पठनीयमस्ति नूतनतया। एतेन द्वैतज्ञानेन अद्वैतज्ञानस्य बाधः निरस्तः। एतेन अद्वैतज्ञानस्य बलवत्वसाधनेन इति अभिप्रायः। द्वयं ज्ञानं यदा विरुद्धविषयकं भवति तदा एकेन ज्ञानेन अपरं ज्ञानं बाध्यते इति स्थितिः। तत्र केन ज्ञानेन कस्य ज्ञानस्य बाधः भवति इत्यत्र नियामकं किम् इत्युक्ते यत् ज्ञानं प्रबलं भवति तत् ज्ञानं दुर्बलं ज्ञानं बाधते इति स्थितिः। यथा इदं रजतं नेदं रजतम् इति स्थले इदं रजतम् इति आदौ ज्ञानम् उत्पद्यते, ततः अनन्तरं नेदं रजतम् इति ज्ञानं भवति। उभयोः विषयः विरुद्धः वर्तते। इदानीम् एकेन ज्ञानेन अपरज्ञानस्य बाधः भवेत्। तत्र नेदं रजतम् इति ज्ञानं प्रबलम्। इदं यत् प्रबलं ज्ञानं वर्तते, इदं प्रबलं ज्ञानं दुर्बलं ज्ञानम् इदं रजतम् इति ज्ञानं बाधते। एवमेव प्रकृते अद्वैतज्ञानं यद्वर्तते तत् बलवत्। किमर्थं बलवत् इत्यत्र हेतुः कथ्यते। परमपुरुषार्थसाधनत्वात् अज्ञातविषयकत्वाच्च इति। परमपुरुषार्थसाधनम् इदम् अद्वैतज्ञानम्, अतः प्रबलम्, अज्ञातविषयकञ्च, तथा च अज्ञातविषयकत्वात् अनन्तरं परमपुरुषार्थसाधनत्वाच्च इदं ज्ञानं बलवत्। इदं ज्ञानं प्रबलम् इत्यतः द्वैतज्ञानम् अनेन नैव बाध्यते, किन्तु अद्वैतज्ञानेन एव द्वैतज्ञानस्य बाधो भवति। द्वैतज्ञानं नाम तत् प्रत्यक्षादिप्रमाणेन वा भवतु श्रुत्या वा भवतु, यत्किञ्चित् येन केनचित् प्रमाणेन भवतु, तत्सर्वम् अपि ज्ञानम् अद्वैतज्ञानेन बाध्यते। किमर्थं बलवत्वात्। पङ्क्तिः पठ्यते। एतेन द्वैतज्ञानेन अद्वैतज्ञानस्य बाधः निरस्तः। अग्रे घटादिद्वैतज्ञानस्य अपि अद्वैतसन्मात्रांशे अज्ञाते प्रामाण्य अभ्युपगमाच्च ज्ञानाज्ञानयोः समानाश्रयविषयत्वनियमात् अभ्युपगमात्। पूर्वपक्षी पुनः शङ्कते। सन्घटः इत्यादि प्रतीतिः वर्तते। शब्दः सम्यक् श्रूयते खलु? आमाचार्य, श्रूयते सम्यक्। सन्घटः इत्यादि प्रतीतिः वर्तते। सन्घटः इत्यादि इत्यादिः या प्रतीतिः वर्तते सा द्वैतप्रतीतिः। इयं प्रत्यक्षात्मिका प्रतीतिः प्रत्यक्षरूपत्वादेव प्रबला। इयं प्रतीतिः अद्वैतज्ञानं बाधते इति पूर्वपक्षी इच्छति। तथा च घटस्सन् इत्यादि प्रत्यक्षज्ञानेन अद्वैतज्ञानस्य बाधा भवतु इति।
तत्र कथ्यते घटः सन् इत्यत्र अंशद्वयं वर्तते घटांशः सदंशः किं सदंशम् आदाय विरोधः कथ्यते तथा च विरोधं कथयित्वा अद्वैतज्ञानस्य बाधः उच्यते अथवा घटांशम् आदाय क्रमः सम्यक् स्मर्तव्यः अस्ति पूर्वमेव उक्तः अस्ति विरुद्धविषयकं ज्ञानद्वयं यदा भवति तदा एकं ज्ञानं प्रबलं ज्ञानं दुर्बलं ज्ञानं बाधते इति नियमः प्रागुक्तः अस्ति सः एव नियमः इदानीमपि स्मर्तव्यः अस्ति सन्घटः इत्यादि ज्ञानं वर्तते अत्र अंशद्वयं वर्तते घटांशः सदंशः किं सदंशम् आदाय विरोधः उच्यमानः अस्ति अथवा घटांशमादाय प्रथमः विकल्पः सदंशमादाय इति सदंशम् आदाय तु विरोधः वक्तुं न शक्यते किमर्थं सदंशः यः वर्तते सः अद्वितीय आत्मस्वरूपः एव तथा हि सदेव सौम्येदमग्र आसीत् एकमेव द्वितीयम् इत्यादि श्रुतिः सत्यं ज्ञानमनन्तं ब्रह्म इत्यादि श्रुतिः च ब्रह्मणः सद्रूपतां कथयति सद्रूपं ब्रह्म इति एतस्मात् ब्रह्मणः सकाशात् एव सर्वस्य प्रपञ्चस्य उत्पत्तिः भवति यतो वा इमानि भूतानि जायन्ते इत्यादि श्रुतिः तत्र प्रमाणम् यदा सर्वेषाम् उत्पत्तिः भवति तदा ब्रह्मणः सत्वम् इति गुणः सर्वेषु अपि कार्येषु अनुवर्तते यथा तन्तौ विद्यमानं रूपं पटे अनुवर्तते एवमेव ब्रह्मणः गुणः सत्वम् आकाशादिषु कार्येषु अनुवर्तते तथा च घटः सन् इत्यत्र यत् सत्वं प्रतीयते तद् ब्रह्मणः एव रूपम् अथवा ब्रह्मणः एव धर्मः एवं किमर्थं स्वीकर्तव्यं सत्वं नाम ब्रह्मणः एव धर्मः इति वा अथवा घटः सन् इत्यत्र यत् सत्वं प्रतीयते तत् ब्रह्मणः एव स्वरूपम् इति किमर्थं स्वीकर्तव्यम् इति चेत् तत्र उच्यते एकेन एव सर्वानुगतेन सत्वेन व्यवहारः उपपादयितुं शक्यते इति एतस्यां स्थितौ घटादिषु सर्वेषु अपि पदार्थेषु अन्यत् सत्वं कल्प्यते इति समीचीनं न किमर्थं समीचीनं न तत्र प्रमाणं नास्ति किंच गौरवं भवति अतः सदंशः यः वर्तते सः अद्वितीय आत्मस्वरूपः एव अद्वितीय आत्मस्वरूपः यः सदंशः इमम् अंशम् आदाय विरोधः वक्तुं नैव शक्यते तथा च सदंशम् आदाय विरोधः अद्वितीय ज्ञानस्य विरोधः इति यत् कथनं तत्तु नैव शक्यते इति जातम् इतः परं घटांशः वर्तते घटांशम् आदाय विरोधः वक्तुं शक्यते वा इत्युक्ते घटांशम् आदाय विरोधः वक्तुं नैव शक्यते किमर्थं घटांशम् आदाय विरोधः वक्तुं न शक्यते प्रथमतया घटः ज्ञातः एव न यदि घटः ज्ञातः स्यात् तर्हि घटांशेन विरोधः वक्तुं शक्यते घटः तावत् नैव ज्ञातः इदानीं प्रश्नः जायते कथं घटः नैव ज्ञातः इति कथ्यते इति तत्र उच्यते घटे अज्ञानं नास्ति अतः घटः ज्ञातः न कः अभिप्रायः सम्यक् निरूप्यते अज्ञानम् अस्माभिः कल्पितम् अस्ति तद् अज्ञानं कल्पितम् इत्युक्ते धर्मिग्राहक प्रमाणेन आत्मनि अध्यस्ततया सिद्ध्यति इति पंक्तिः स्मर्तव्या तत्पंक्त्यनुसारेण आत्मनि एव कल्प्यते अज्ञानम् तथा च इदम् अज्ञानम् आत्मनि कल्प्यते इति अर्थः सिद्धः अज्ञाने अज्ञानम् आत्मनि कल्पितम् इति जातम् अस्य अज्ञानस्य विषयः कः
इति प्रश्ने सति तत्रापि उच्यते अज्ञानस्य विषयः अपि भवति आत्मा। अज्ञानस्य विषयः आत्मा इति किमर्थम् इति चेत् आत्मा वा अरे द्रष्टव्यः इत्यादि श्रुतिवाक्यं स्मर्तव्यं। तत्र अज्ञातत्वेन आत्मा एव निर्दिष्टः अस्ति, दर्शनार्हः आत्मा एव इति कथितमस्ति। तथा च अज्ञातः अज्ञानस्य विषयः आत्मा एव। एवञ्च अज्ञानं प्रमाणेन आत्मनि सिद्ध्यति, विषयः अपि आत्मा इति सिद्धम्। अत्र अज्ञानम् आत्मनि कल्प्यते इत्यत्र प्रयोजनम् अपि अस्ति। यदि अज्ञानम् आत्मनि नैव कल्प्येत तर्हि काचित् अनुपपत्तिः भवति। का सा अनुपपत्तिः? अद्वितीयं यद् ब्रह्म तत् स्वप्रकाशम्। यदि आवरणात्मकम् अज्ञानम् आत्मनि नैव कल्प्येत तर्हि अद्वितीयं ब्रह्म अथवा अद्वितीयम् आत्मतत्त्वं सर्वदा प्रकाश्येत। अतः प्रकाशः न भवेत् इति एतदुपपादनार्थम् अपि अद्वितीये आत्मनि अवश्यम् अज्ञानं कल्पनीयम्। तथा च अद्वितीये आत्मनि अज्ञानं कल्प्यते इत्यत्र प्रमाणं वर्तते, अद्वितीये आत्मनि अज्ञानं कल्पनीयम् इत्यत्र प्रयोजनं च वर्तते इति सिद्धम्। परन्तु जडे अज्ञानं नैव कल्पनीयं। जडे अज्ञानं कुतः न कल्पनीयं? प्रमाणं नास्ति इति कृत्वा न कल्पनीयं। प्रमाणं किमस्ति? जडे अज्ञानमस्ति इत्यत्र प्रमाणं नास्ति, द्वितीयं प्रयोजनमपि नास्ति, जडं न प्रकाशते खलु। न प्रकाशते इति एतद्दशायां जडे किमर्थम् अज्ञानं कल्पनीयम्? अज्ञानं नैव कल्पनीयं। तथा च अज्ञानं जडे नास्ति इति सिद्धं। तावता किमागतं? तावता भवद्भिः घटः न ज्ञातः इति किमर्थम् उच्यते इति चेत् तत्र कश्चन नियमः अस्ति। ज्ञान अज्ञानयोः समान आश्रय विषयकत्वम् इति। ज्ञान अज्ञानयोः समान आश्रय विषयकत्वम् इति नियमस्य आकारः। यः ज्ञानस्य आश्रयः भवति, न एवं न, यः अज्ञानस्य आश्रयः भवति सः एव ज्ञानस्य अपि आश्रयः भवति। एवमेव यः अज्ञानस्य विषयः भवति सः एव ज्ञानस्य अपि विषयो भवति। प्रकृते अज्ञानं घटे न कल्पितमस्ति, जडे न कल्पितमस्ति। तथा च अज्ञानस्य आश्रयः अपि न घटादि जडपदार्थः, अज्ञानस्य विषयोऽपि न घटादिः जडपदार्थः। अतः घटादिः जडपदार्थः ज्ञानस्य अपि आश्रयो न, ज्ञानस्य विषयोऽपि न। एवं ज्ञानस्य विषयो न ज्ञानस्य विषयो न जडपदार्थः इति सिद्धे सः ज्ञातः इति व्यवहारः असमीचीनः इति सिद्ध्यति। स्वविषये प्रमाणं न रक्षति इति अभिप्रायः अस्ति। तथा च घटः ज्ञातः इति एतदेव न उपपद्यते। किमर्थं न उपपद्यते? घटे ज्ञातत्वं नाम अज्ञान विषयत्वम् इदं नास्ति। अज्ञान विषयत्वं किमर्थं नास्ति? अज्ञानं घटे नैव कल्पितमस्ति खलु। अतः अज्ञानस्य विषयः घटः न इति सिद्धम्। तथा च घटः यदि ज्ञातः स्यात् तर्हि घटांशमादाय अद्वैतज्ञानस्य विरोधः वक्तुं शक्यते स्म। परन्तु प्रकृते घटः ज्ञातः एव न इति कृत्वा घटांशम् आदाय विरोधः आक्षेप्तुं नैव शक्यते। इतः परं पङ्क्तिसमन्वयं कुर्मः। पश्यन्तु, घटादिद्वैतज्ञानस्य अपि अद्वैतसन्मात्रांशे अज्ञाते प्रामाण्य अभ्युपगमाच्च प्रामाण्यम् इत्यस्य प्रमात्वम् इति प्रकृते अर्थः। प्रमानिष्ठं प्रामाण्यम् इह विवक्षितम् अस्ति।
प्रमानिष्ठं प्रामाण्यं प्रमाणनिष्ठं प्रामाण्यम् इति अस्माभिः श्रुतं भवति। प्रमायाः लक्षणं किम् इत्युक्ते अनधिगत अबाधितार्थ विषयकं ज्ञानं प्रमा, तस्य भावः प्रमात्वम् इदमेव प्रामाण्यम् इति इह विवक्षितम् अस्ति। कदाचित् पूर्वं पाठनवेलायां व्यावहारिक तत्त्ववेदकत्व लक्षणं प्रामाण्यम् इत्यादिकं कथितम् आसीत्। तत्र तु प्रमाणनिष्ठं प्रामाण्यं विवक्षितम् अस्ति। प्रमाणं नाम किम्? अनधिगत अबाधितार्थ विषयक ज्ञानजनकं प्रमाणं। तत्र प्रमाणत्वं वर्तते, तस्य एव प्रामाण्यम् इति नाम। प्रकृते तु प्रमानिष्ठं प्रामाण्यं विवक्षितम्। प्रामाण्यं घटादिद्वैत ज्ञानस्य केनांशेन? घटांशेन न, किन्तु अद्वैत सन्मात्रांशेन एव। पंक्तिः पठ्यते घटादिद्वैत ज्ञानस्य अपि अद्वैत सन्मात्रांशे अज्ञाते प्रामाण्य अभ्युपगमाच्च घटांशे प्रामाण्यं नास्ति। ज्ञान अज्ञानयोः समानाश्रय विषयकत्वनियमात्, विषयत्वनियमात् इति अस्ति, विषयकत्वनियमात् इत्यपि कुत्रचित् पाठः। जडे च प्रमाण प्रयोजन अभावेन अज्ञान अनभ्युपगमात्। जडे अज्ञानम् अस्ति इत्यत्र प्रमाणं नास्ति, अज्ञानम् इति नास्ति, प्रयोजनं च नास्ति इत्यतः इति अभिप्रायः। जडे च प्रमाण प्रयोजन अभावेन अज्ञान अनभ्युपगमात्। एवं निरूपणे कृते सति कश्चित् प्रश्नः आयाति। अस्तु, केनचित् प्रकारेण भवद्भिः जडे अज्ञानं न कल्पनीयम् इति निरूपितं, परन्तु अस्माकम् अनुभवः अस्ति अहं घटं न जानामि इति। अहं इति अनुभवः अनुभवे अज्ञानं विषयः अस्ति। तस्य अज्ञानस्य कः विषयः इत्युक्ते घटः एव विषयः। तथा च अज्ञानस्य विषयः घटः इति प्रसिद्धमेव खलु इति चेत् तत्र कथ्यते। एतस्मात् प्राक् एकः वेदान्तस्य सिद्धान्तः अवगन्तव्यः अस्ति, तत् कथयामि। एकं क्षणम्। वेदांत सिद्धांतानुसारेण सर्वम् अपि जगति विद्यमानं सर्वम् अपि आत्मनि अध्यस्ततया एव उत्पद्यते। आत्मनि आरोपितम् उत्पद्यते, अध्यस्ततया उत्पद्यते इत्यस्य कः अभिप्रायः? यथा सर्पः रज्ज्वाम् उत्पद्यते। रज्ज्वां कथम् उत्पद्यते? रज्ज्वाम् आरोपिततया उत्पद्यते। एवमेव सर्वः अपि प्रपञ्चे विद्यमानः पदार्थः चैतन्ये आरोपिततया एव उत्पद्यते। यत् यस्मिन् चैतन्ये घटादि पदार्थः उत्पद्यते तच्चैतन्यं घटावच्छिन्नं चैतन्यम् इति कथ्यते। इदानीं घटः अस्ति, सः कस्मिंश्चित् चैतन्ये अध्यस्ततया उत्पन्नः। इदानीम् अध्यस्तः खलु, यस्मिन् चैतन्ये अध्यस्तः तच्चैतन्यं घटेन अवच्छिन्नम् इति कथ्यते। तथा च घटावच्छिन्न चैतन्ये घटः अध्यस्तः इति व्यवहारः सिद्ध्यति। घटः तावत् अवच्छेदकः भवति, चैतन्यम् अवच्छिन्नं भवति। एवमेव पटः यस्मिन् चैतन्ये अध्यस्ततया उत्पद्यते तच्चैतन्यं पटावच्छिन्नं चैतन्यम् इति कथ्यते। एवमेव सर्वत्रापि योजनीयं भवति। प्रकृते अस्माकम् उपयोगः तस्य अस्ति इति कृत्वा निरूपणं कृतं, प्रकृतम् अनुसरामः। घटः अज्ञातः
इति व्यवहारः कथम् इति प्रश्नः आसीत्। तत्र समाधानं दीयते। घटः चैतन्ये, घटावच्छिन्न चैतन्ये अध्यस्तः वर्तते। घटावच्छिन्न चैतन्य विषयकम् एव इदम् अज्ञानम्। घटावच्छिन्न चैतन्य विषयकेण अज्ञानेन एव घटः न ज्ञायते इति व्यवहारः उपपाद्यते। एवम् अत्र प्रक्रिया अस्ति। घटः वर्तते, घटः चैतन्यस्य अवच्छेदकः। चैतन्ये अज्ञानं वर्तते, चैतन्यनिष्ठम् अज्ञानं। चैतन्यनिष्ठम् अज्ञानं केन सम्बन्धेन अस्ति? विषयता सम्बन्धेन अस्ति। तथा च अज्ञानं चैतन्यविषयकम् इति सिद्धम्। इदं यच्चैतन्यविषयकम् अज्ञानं वर्तते तस्मिन् चैतन्ये विषयता अस्ति। अस्याः विषयतायाः अवच्छेदकः भवति घटः। पुनः निरूपणं करोमि। ईषत् तर्कभाषा येषां न अवगता अस्ति तेषां कदाचित् क्लेशः स्यात्। चैतन्यं चैतन्यस्य विषयः भवति, विपरीतं वक्तव्यम्। अज्ञानम् अज्ञानस्य विषयः भवति चैतन्यं। चैतन्ये विषयता अस्ति। अस्याः विषयतायाः अवच्छेदकः भवति घटः। तथा च घटावच्छिन्न चैतन्ये या विषयता अस्ति तस्याः विषयतायाः अवच्छेदकः अयं घटः। विषयतायाः अवच्छेदकः इति कृत्वा घटे अज्ञातः इति व्यवहारः उपपद्यते इति अभिप्रायः। इदं यदि क्लिष्टं जायते तर्हि सरलतया अपि कथ्यते, तदपि श्रूयताम्। घटे एव वस्तुतः अज्ञानमस्ति, न चैतन्ये एव अज्ञानम् अस्ति, चैतन्यविषयकम् एव अज्ञानं। तदवच्छेदकः भवति घटः। चैतन्ये विद्यमानम् अज्ञानम् एव घटे आरोप्य उच्यते घटः अज्ञातः इति। वस्तुतः तत्र घटे अज्ञानं नास्त्येव। इदं सरलतया कथनं। पंक्तिं पठामि। तदवच्छिन्न चैतन्य अज्ञानादेव। तदवच्छिन्नं नाम घटावच्छिन्नम् इति स्वीकुर्मः। घटावच्छिन्न चैतन्य अज्ञानादेव तत्रापि घटे अपि अज्ञान व्यवहारोपपत्तेः कुत्रचित् अज्ञात व्यवहारोपपत्तेः इत्यपि अस्ति, क्लेशो नास्ति। इदानीं सर्वाः अपि प्रमाः अज्ञात विषयिण्यः एव इति अस्माभिः निरूपितम् अस्ति। तत् कुतः इति पृच्छ्यते। अज्ञात विषयकं ज्ञानं प्रमा इति किमर्थं स्वीकर्तव्यम्? अज्ञात विषयकं प्रमा इत्यत्र विषयस्य विशेषणं वर्तते अज्ञातत्वम् इति। इदं विशेषणं किमर्थं दीयते? अस्य विशेषणस्य का अपेक्षा इति तत्र कथ्यते। अज्ञात विषयकं ज्ञानम् एव प्रमा भवति। अज्ञात विषयक ज्ञानस्य एव प्रमात्वं प्रामाण्यं भवति। यदि अज्ञातत्वं विषय विशेषणं न स्यात् तर्हि स्मृतेः अपि प्रमात्वं स्यात्। स्मृतौ यः विषयः वर्तते सः विषयः पूर्वमेव ज्ञातः अस्ति। एवं स्थिते मया पुस्तकम् अन्यदाद्रीयते, अतः PDF पृष्ठसङ्ख्या मया वक्तुं न शक्यते। यदि कैश्चित् मेसेज् क्रियते तर्हि सम्यक् भवति। अहं तु अन्यत् पुस्तकम् आधृत्य पाठयामि। वर्तनं क्रियते। यदि तावत् अज्ञातत्वम् इति विषयविशेषणं न दीयते तर्हि स्मृतेः अपि प्रमात्वं स्यात्। किमर्थम् इत्युक्ते स्मृतौ विषयः यः वर्तते सः ज्ञातः एव। ज्ञातं विषयं विषयीकरोति स्मृतिः।
तथा च ज्ञातविषयिण्यां स्मृतौ अपि प्रमात्वं स्यात्। अतः स्मृतौ प्रमात्वं वारणीयम् अस्ति इति कृत्वा अवश्यम् अज्ञातत्वम् इति विषये विशेषणं देयम् एव। इदम् एकम् अन्यदपि अस्ति वस्तुतः। यदि तावत् स्मृतेः प्रमात्वम् अभ्युपगम्यते तर्हि स्मृतिजनकस्य संस्कारस्य प्रमाकरणत्वम् आयाति। संस्कारस्य प्रमाकरणत्वं प्रमाणत्वं कैश्चिदपि नैव इष्यते। अतः अपि अवश्यं विषये अज्ञातत्वम् इति विशेषणं देयमेव। इदमेव अग्रे कथयन्ति। सर्वप्रमाणानां च अज्ञातज्ञापकत्वेन एव प्रामाण्यात् इति। अन्यथा स्मृतेः अपि तदापत्तिरिति। अत्र पश्यन्तु, मया कथनवेलायाम् अज्ञातविषयकत्वेन इति कथनं कृतं। ग्रन्थकारैस्तु अज्ञातज्ञापकत्वेन इति कथनम् अस्ति। अत्र योजने कश्चित् क्लेशः अस्ति। अज्ञातज्ञापकम् इत्यत्र ज्ञापकम् इति अर्थः न विवक्षितः अस्ति। नाम ज्ञाप्यते अनेन इति ज्ञापकम् इति अर्थः न विवक्षितः अस्ति। तथा अर्थः स्वीक्रियते चेत् तदानीं प्रमाणम् इति अर्थः सिद्ध्यति। प्रमाणनिष्ठं प्रामाण्यम् उक्तम् इति अर्थः सिद्धः भवति। अज्ञातज्ञापकत्वेन इत्यस्य अज्ञातविषयकं ज्ञानं जनयति इति साक्षात् अर्थः सिद्ध्यति। परन्तु एतादृशः अर्थः स्वीक्रियते चेत् अग्रे या पङ्क्तिः अस्ति अन्यथा स्मृतेः अपि तदापत्तिः इति, इयं पङ्क्तिः योजयितुं न शक्यते। अतः मया किम् उक्तम् इत्युक्ते अज्ञातविषयकत्वेन इति उक्तं। तथा च सर्वाः अपि प्रमाः अज्ञातं विषयं विषयीकुर्वन्त्यः एव प्रमाः भवन्ति। तासां प्रमात्वं तदा एव सिद्ध्यति इत्येव अर्थं वदामः। पंक्तिं पुनः पठामि। सर्वप्रमाणानां च अज्ञातज्ञापकत्वेन एव प्रामाण्यात् अन्यथा स्मृतेः अपि तदापत्तिः। अन्यथा अज्ञातज्ञापकत्वं यदि नैव अभ्युपगम्यते, अज्ञातविषयकत्वं यदि नैव अभ्युपगम्यते तर्हि स्मृतेः अपि तदापत्तिः, प्रमात्वापत्तिः, प्रामाण्यापत्तिः इति अर्थः। एवं वेदान्तेषु सर्वत्र एवं विधविरोधे अयमेव परिहारः। पंक्तिः अत्यन्तं समीचीना अस्ति। क्षणम्। एवं विध विरोधे नाम परस्परं विरुद्धः अर्थः कथ्यते इति विरोधः प्राक् प्रदर्शितः। तादृशः यदि विरोधः प्रतिभाति तर्हि अयमेव परिहारः कर्तव्यः। तत्र तात्पर्यं नास्ति, अद्वितीये वस्तुनि एव तात्पर्यम् अस्ति इति विरोधः परिहर्तव्यः। एवं विध विरोधेषु एवं वेदान्तेषु सर्वत्र एवं विध विरोधे पूर्वं विकल्पाः न संभवन्ति इति विरोधः प्रदर्शितः खलु। तस्मिन् विरोधे अयमेव परिहारः। तत्र तात्पर्यं नास्ति, अद्वितीये वस्तुनि एव तात्पर्यम् अस्ति इति परिहारः वक्तव्यः। तदाहुः वार्तिककारपादाः सुरेश्वराचार्याः कथयन्ति। प्रसिद्धः अयं श्लोकः कण्ठेन धर्तुं शक्यते। यया यया भवेत् पुंसां व्युत्पत्तिः प्रत्यगात्मनि सा सैव प्रक्रिया ज्ञेया साध्वी सा च अनवस्थिता इति। यया यया प्रक्रियया व्युत्पत्तिः पुंसां भवेत्। व्युत्पत्तिः नाम दृढ़ा बुद्धिः इत्यर्थः। प्रत्यगात्मनि अद्वितीये आत्मनि इति अर्थं प्रकृते स्वीकुर्मः। प्रत्यगात्मनि अद्वितीय आत्मनि पुंसां यया यया प्रक्रियया व्युत्पत्तिः दृढ़ा बुद्धिः भवेत् सा सैव प्रक्रिया साध्वी ज्ञेया। सा एव प्रक्रिया समीचीना प्रामाणिकी इति ज्ञेया। अनन्तरं कथयन्ति सा चानवस्थिता
सा अनवस्थिता अनवस्थिता इत्यस्य अप्रतिष्ठिता इति साक्षादर्थः विवक्षितः अर्थः स्वांशे प्रामाण्यरहिता इति इदानीं जीवेश्वरादिव्यवस्था उपपादिता तासु व्यवस्थासु व्यवस्थायाः तासु व्यवस्थासु प्रामाण्यं नास्ति किन्तु अद्वितीये ब्रह्मणि एव तात्पर्यम् अस्ति इति अभिप्रायः अनवस्थिता इति पदस्य साक्षादर्थः अप्रतिष्ठिता इति परन्तु सः अर्थः अत्र कथं योजनीयः इत्यत्र क्लेशो भवति अतः व्याख्याकाराः स्वयं लिखन्ति स्वांशे प्रामाण्यरहिता इति स्वं प्रक्रिया तत्र प्रामाण्यं नास्ति इति अभिप्रायः पुनः पंक्तिः पठ्यते यया यया भवेत् पुंसां व्युत्पत्तिः प्रत्यगात्मनि सा सैव प्रक्रिया ज्ञेया साध्वी सा चानवस्थिता इति एवं श्लोकं श्रुत्वा कस्यचित् प्रश्नः आगच्छति तर्हि याः प्रक्रियाः द्वैतिनां वा नैयायिकानां वा अन्येषां वा सन्ति याः प्रक्रियाः सन्ति तासां प्रक्रियाणामपि उपादेयता अस्ति वा इति तत्र कथ्यते अग्रे श्रुतितात्पर्यविषयीभूतार्थविरुद्धं च हेयम् इति शतशः उद्घोषितम् अस्माभिः बहुवारम् अस्माभिः कथितमस्ति श्रुतितात्पर्यविषयीभूतार्थविरुद्धः चेत् विरुद्धा चेत् सा प्रक्रिया न उपादेया इति आचार्यैः अपि कथितमस्ति दुस्तर्कात् सुविरम्यतां श्रुतिमतस्तर्कोऽनुसन्धीयताम् इति श्रुत्यनुसारी यः तर्कः अथवा श्रुत्यनुसारी या प्रक्रिया सा तु उपादातुम् अवश्यं शक्यते एव परन्तु श्रुतिविरोधी यः तर्कः श्रुतिविरोधं सोढ्वा अपि या प्रक्रिया अन्यैः उपस्थाप्यते सः तर्कः सा प्रक्रिया न उपादेया पंक्तिं पठामि श्रुति तात्पर्य विषयीभूतार्थ विरुद्धं च हेयम् इति शतशः उद्घोषितम् अस्माभिः तस्मान्न किञ्चित् एतत् अतः आक्षेपः यः कृतः सः वृथा एव अस्ति अत्र किमपि प्रयोजनं नास्ति इति अभिप्रायः तदेवं जीवस्य उपाधिना अभिभूतत्वात् संसारोपलब्धिः जीवस्य एव संसारः भवति ईश्वरस्य संसारो न इति अग्रे निरूप्यते उपाधिधर्माः जीवे सन्ति उपाधिधर्माः जीवे सन्ति इति कृत्वा जीवे एव संसारस्य उपलब्धिः भवति जीवः कर्ता भोक्ता इत्यादि अनुभवं प्राप्नोति कर्तृत्वादिकं मनसि विद्यमानम् आत्मनि आरोपयति तथा च संसारम् अनुभवति इति अस्माभिः प्रागेव पठितमस्ति सा पंक्तिः पुनः स्मर्तव्या पंक्तिं पुनः पठामि तदेवं जीवस्य उपाधिना अभिभूतत्वात् संसारोपलब्धिः ईश्वरस्य एवं न अग्रे कथ्यते महेश्वरस्य तु उपाधिवशित्वात् सर्वज्ञत्वादिकम् इति सम्यक् उपपद्यते व्यवस्था इयं व्यवस्था वस्तुतः अग्रे उपपादनीया अस्ति विस्तृतरूपेण इदानीं संक्षिप्तरूपेण एव कथयन्ति उपाधिवशित्वात् इति उपाधिः अज्ञानम् एतस्य वशे वर्तते इति अभिप्रायः पंक्तिं पुनः पठामि परमेश्वरस्य तु उपाधिवशित्वात् सर्वज्ञत्वादिकम् इति सम्यक् उपपद्यते व्यवस्था अत्र उपपादनीयं किमपि नास्ति पठनेन एव अवगम्यते अतः पठनमेव कृत्वा अग्रे गम्यते इतः परं प्रतिकर्म व्यवस्थायाः उपपादनम् आरभ्यते पंक्तिः एवमस्ति ननु भवतु अविद्यावशात् जीवेश्वर विभाग व्यवस्था मानमेयादि प्रतिकर्म व्यवस्था तु कथम् इति चेत् उच्यते मानमेयादि प्रतिकर्म व्यवस्था कथं भवति इति प्रश्नः मानमेयादि प्रतिकर्म व्यवस्था इति शब्दस्य कः अर्थः केनचित् एव कदाचित् किञ्चित् अवगम्यते सर्वदा सर्वेण सर्वं न अवगम्यते इति व्यवस्था उपपादनीया सर्वेण अपि दार्शनिकेन सर्वेण अपि भवतां मते कथम् उपपद्यते इति प्रश्नः
अत्र प्रतिकर्मव्यवस्था इति अस्ति। कर्मशब्दस्य विषयः इति अर्थः। प्रतिज्ञानं विषयव्यवस्था प्रतिकर्मव्यवस्था। अस्मिन् ज्ञाने अयमेव विषयः, इदमेव प्रमाणम्, अयमेव ज्ञाता इत्यादि व्यवस्था प्रतिकर्मव्यवस्था। सर्वदा सर्वं सर्वेण नैव अवगम्यते, इदमपि उपपादनीयमस्ति, इदमपि प्रतिकर्मव्यवस्थायामेव आगच्छति। पङ्क्तिः पुनः पठ्यते। ननु भवतु अविद्यावशात् जीवेश्वर विभागव्यवस्था स्पष्टं, मानमेयादि प्रतिकर्मव्यवस्था तु कथम् इति चेत् उच्यते। पुनः अज्ञानस्य विषये किञ्चित् निरूप्यते। दृश्यत्वात् जडत्वात् विनाशित्वाच्च परिच्छिन्ना अपि अविद्या अनिर्वचनीयत्वेन विचारा सह आवरणविक्षेपशक्तिद्वयवती सर्वगतं चिदात्मानम् आवृणोति अंगुलिः इव नयनसन्निहिता सूर्यमण्डलम्। अज्ञानम् अथवा अविद्या चिदात्मानम् आवृणोति इत्ययः। अविद्या आवृणोति इति एतावदेव अस्ति। अविद्यायाः विशेषणानि अन्यानि दत्तानि सन्ति। घटादयः तावत् दृश्याः। दृश्याः नाम ज्ञानस्य विषयीभूताः इति अर्थं प्रकृते स्वीकुर्मः। तेषु दृश्येषु घटादिषु परिच्छिन्नत्वम् अपि अस्ति। तथा च एका व्याप्तिः सिद्ध्यति, यत्र यत्र दृश्यत्वं तत्र तत्र परिच्छिन्नत्वम् इति। एवमेव अन्या अपि व्याप्तिः। घटादयः दृश्याः यथा तद्वत् जडाः अपि व्याप्तिः एवं भवति। घटादयः दृश्याः, यत्र यत्र जडत्वं तत्र तत्र परिच्छिन्नत्वं। तत्र घटादिषु परिच्छिन्नत्वम् अस्ति इति प्रागेव उक्तम्। अनन्तरं घटादयः पदार्थाः विनाशिनः वर्तन्ते, विनाशित्वं घटादिषु वर्तते। अतः एवमेव परिच्छिन्नत्वम् अपि अस्ति। अन्या अपि व्याप्तिः सिद्ध्यति, यत्र यत्र विनाशित्वं तत्र तत्र परिच्छिन्नत्वम् इति। व्याप्तित्रयं, यत्र यत्र दृश्यत्वं तत्र तत्र परिच्छिन्नत्वं, यत्र यत्र जडत्वं तत्र तत्र परिच्छिन्नत्वं, यत्र यत्र विनाशित्वं तत्र तत्र परिच्छिन्नत्वम् इति। इदं घटादिषु गृहीतम् अस्ति। इतः परं व्याप्तित्रयम् आदाय एकम् अनुमानं कुर्मः। अविद्या परिच्छिन्ना दृश्यत्वात् जडत्वात् विनाशित्वात् इति। यथा घटादयः सकृदेव उच्यते। यथा घटादिषु दृश्यत्वात् जडत्वात् विनाशित्वाच्च परिच्छिन्नत्वं वर्तते। प्रत्येकम् इह हेतुः पुनः वदामि। दृश्यत्वात् जडत्वात् विनाशित्वाच्च परिच्छिन्नत्वं वर्तते। एवमेव अविद्यायामपि दृश्यत्वमस्ति, जडत्वमस्ति, परिच्छिन्नत्वम् अस्ति इति कृत्वा न विनाशित्वम् अस्ति इति कृत्वा परिच्छिन्नत्वम् अपि अस्ति। तथा च इयम् अविद्या परिच्छिन्ना। परिच्छिन्ना नाम सर्वव्यापिका न इति अर्थः। अयम् अंशः नूतनः न, अस्माभिः बहुधा श्रुतः भवति। स्वयं भगवान् कृष्णः कथयति, विष्टभ्याहमिदं कृत्स्नम् एकांशेन स्थितो जगत्। एकेन अंशेन इदं सर्वम् अहं धरामि इति कृष्णः कथयति। एवमेव पादोऽस्य सर्वा भूतानि त्रिपादस्यामृतं दिवि इति। तत्रापि अवगम्यते परमात्मनः एकस्मिन्नेव अंशे माया अस्ति इति। अनेन परिच्छिन्नत्वम् अवगम्यते। विद्यारण्यस्वामिनः पञ्चदश्याम् एकं श्लोकं कथयन्ति। तं श्लोकम् अपि अहम् उद्धर्तुम् इच्छामि। न कृत्स्नः ब्रह्मवृत्तिः सा शक्तिः किन्तु एकदेशभाक्। घटशक्तिः यथा भूमौ स्निग्धमृद्येव वर्तते इति। कः अभिप्रायः? इयं या ब्रह्मणः शक्तिः माया सा न माया न, किन्तु एकदेशभाक्, एकस्मिन् देशे एव वर्तते इति अभिप्रायः। कथम्? उदाहरणं कथयन्ति। घटशक्तिः यथा भूमौ स्निग्धमृद्येव वर्तते, यथा भूमौ स्निग्धमृदि एव घटशक्तिः वर्तते। सर्वत्र घटशक्तिर्नास्ति, एकस्मिन् एव अंशे वर्तते। एवमेव अज्ञानं
माया ब्रह्मणः एकस्मिन् अंशे एव वर्तते। इदमेव सर्वं इदं सर्वं मनसि स्थापनीयं। मनसि स्थापयित्वा पङ्क्तिः पठनीया। दृश्यत्वात् जडत्वात् विनाशित्वात् च परिच्छिन्ना अपि अविद्या। इयम् अविद्या या वर्तते सा परिच्छिन्ना। अग्रे अनिर्वचनीयत्वेन विचारा सह। इयं या अविद्या वर्तते सा अनिर्वचनीया। इदं तु प्रागेव पाठितमस्ति सदसद्भ्याम् अनिर्वचनीयम् इति। सदसद्भ्याम् अनिर्वचनीयम् इति कृत्वा एव इयं विचारा सह धर्मे भिन्ना भिन्नतया निरूपयितुं न शक्यते इति अभिप्रायः। धर्मिणः सकाशात् भिन्ना इति अपि वक्तुं न शक्यते, धर्मिणः सकाशात् अभिन्ना इत्यपि वक्तुं न शक्यते। तादृशी इयम् अविद्या। विचारासः इत्यस्य अयमर्थः उक्तः अस्ति। धर्मि भिन्नत्व अभिन्नत्वाभ्यां निरूपण अनरः इति। अस्य पदस्य अयम् अन्यः अपि अर्थः भवितुम् अर्हति। विचारं न सहते अविद्या इति। यदा विचारः क्रियते तदानीम् अविद्या नष्टा भवति। तथा च इयम् अविद्या विचारा सह तदेव कथितम् अनिर्वचनीयत्वेन विचारा सह। अस्याः अविद्यायाः शक्तिद्वयमस्ति। तत् कथ्यते आवरणविक्षेपशक्तिद्वयवती। आवरणशक्तिः विक्षेपशक्तिः इति शक्तिद्वयम्। आवरणं कर्तुं शक्तिः अस्ति, विक्षेपं कर्तुं नाम विक्षेपः नाम उत्पादनम् इत्यर्थः। उत्पादनं कर्तुम् अपि सामर्थ्यमस्ति। एतावदवगच्छामः। आवरणशक्तेः विषये अग्रे ग्रन्थकाराः एव स्वयं स्पष्टतया लिखन्ति। विक्षेपशक्तिः नाम अज्ञानस्य उत्पादनं कर्तुं सामर्थ्यम् एव विक्षेपशक्तिः। जातं सर्वगतं चिदात्मानम् आवृणोति। सर्वगतं चिदात्मानम्, आत्मा तु अपरिच्छिन्नः वर्तते, अपरिच्छिन्नम् आत्मानम् आवृणोति। एतत् सदृशी एव पङ्क्तिः अस्माभिः वेदान्तसारे पठिता भवति। अज्ञानं तु परिच्छिन्नं चेदपि अपरिच्छिन्नम् आत्मानम् आवृणोति। अल्पः अपि मेघः अनेकयोजनायतम् आदित्यमण्डलम् अवलोकयितृपथपिदायकतया आच्छादयति इव इति पङ्क्तिः अस्ति। तादृशी एव अत्रापि पङ्क्तिः। चिदात्मानम् आवृणोति। परिच्छिन्ना अविद्या अपरिच्छिन्नं चिदात्मानम् आवृणोति। उदाहरणं किं? भोः, लोके तावत् यः लघुपदार्थः सः ततोपि महता पदार्थेन आच्छाद्यते इति दृष्टमस्ति। प्रकृते अपरिच्छिन्नम् आत्मानं परिच्छिन्नः कथं परिच्छिन्ना अविद्या कथम् आवृणोति इति तत्र कथ्यते। अङ्गुलिरिव नयनसन्निहिता सूर्यमण्डलं। नयनस्य अग्रे अङ्गुलिः स्थापिता, सा यथा सूर्यमण्डलम् आवृणोति तद्वत् इयमपि अविद्या आत्मानम् अपरिच्छिन्नम् आवृणोति। अग्रे तत्र चक्षुषः एव आवरणे अङ्गुलेः अपि अभानप्रसङ्गात्। कश्चित् प्रश्नं करोति, भोः सूर्यमण्डलस्य आवरणम् इति किमर्थं? चक्षुषः एव अङ्गुल्या आवरणं जातम् इति स्वीकरोतु। चक्षुषः आवरणं जायते चेदपि तदानीमपि सूर्यमण्डलं न दृश्यते इति। एतस्यां स्थितौ महत् सूर्यमण्डलम् अल्प अङ्गुल्या आच्छाद्यते इति किमर्थं कल्पना कर्तव्या इति। तत्र उच्यते, यदि चक्षुषः एव आवरणं स्यात्, सूर्यमण्डलस्य आवरणं न स्यात्, तर्हि चक्षुषा अङ्गुलिदर्शनं कथं क्रियते? चक्षुः तु आच्छादितं खलु, चक्षुषः आवरणं जातं खलु। चक्षुषः आवरणं जातम् इति कृत्वा चक्षुषा कथम् अङ्गुलीग्रहणं भवितुमर्हति? अङ्गुलीग्रहणं नैव स्यात् इति आक्षेपः। पश्यन्तु, तत्र चक्षुषः एव आवरणे अङ्गुलेः अपि अभानप्रसङ्गात्। अन्यम् अपि हेतुं प्रदर्शयन्ति। समीचीनः हेतुः। अधिष्ठानावरणम् अन्तरेण विक्षेपानुपपत्तेः। पुरतः रज्जुः वर्तते, रज्ज्वां सर्पं विक्षिपति अज्ञानम् इति वेदान्तिनां प्रक्रिया। रज्ज्वां तत्काले एव अनिर्वचनीयं रजतम् उत्पद्यते। इदम् अनिर्वचनीयं रजतं कथम् उत्पद्यते? तत्र उच्यते अज्ञानं तत्र कारणम् इति।
तथा च अज्ञानवशात् रजत न रज्ज्वां सर्पः उत्पद्यते इति अर्थः सिद्ध्यति। रज्ज्वां सर्पः उत्पादनीयः चेत् ततः प्राक् अवश्यं रज्जुस्वरूपस्य आवरणं कर्तव्यम्। यदि रज्जुस्वरूप आवरणमेव नास्ति तर्हि सर्पस्य विक्षेपः कर्तुं न शक्यते। यदि रज्ज्वाः आवरणं भवति तर्हि सर्पस्य विक्षेपः कर्तुं शक्यते। यदि तावत् चक्षुषः एव आवरणम् इतिवत् यः पश्यति तस्य एव आवरणम् आत्मनः आवरणम् अस्ति इति उच्येत, तर्हि आत्मनि यः अयं सर्वः प्रपञ्चः विक्षिप्तः अस्ति तस्य विक्षेपस्य उपपादनं कर्तुं न शक्यते। यदि अधिष्ठानम् आवृतं तर्हि एव अधिष्ठाने कस्यचित् पदार्थस्य विक्षेपः कर्तुं शक्यते, अन्यथा तु कस्यचित् पदार्थस्य विक्षेपः कर्तुं न शक्यते। एतद्विषये पुनः अपि श्वः निरूपणं क्रियते, इतोपि किञ्चित् निरूपणम् अपेक्षितमस्ति। अद्य तु अत्र एव समापयामि। श्रीशङ्कराचार्य नवावतारं विश्वेश्वरं विश्वगुरुं प्रणम्य वेदान्तशास्त्रश्रवणालसानां बोधाय कुर्वे कमपि प्रबन्धम्। धन्यवादः। प्रश्नाः इदानीं भवितुमर्हन्ति।